पंचमुख हनुमन्मन्त्रस्य ब्रह्मा ऋषि गायत्री छन्दः पंचमुख विराट हनुमान् देवा बीजं श्रीं शक्तिः क्लौं कीलकं क्रूं कवचं क्रैं अस्त्राय फट्टिति दिग्बन्धः చేతులకు భారం చేతులకి ఇట్లా పెట్టిన श्रीगरुड उवाच सजानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकराळवदनं भ्रुकुटीकुटिलेक्षणम् अश्वैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्दलम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालस्वररोगादिचनं तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्ष्येण विप्रेन्द्रतारकाख्यं महासुरम् जघानशरणं तस्यात् सर्वशत्रुहरं परम् ज्ञात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खड्माङ्गं पशवन्भुजपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपानं मुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतादनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम् पञ्चास्यमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरुपशोभिताङ्गं पिङ्गाक्षमाध्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर मुञ्चति मुञ्चति वामलता हरिमत्कटाय स्वाहा पंचवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा दक्षिणमुखाय कराळव
प्रमथनाय स्वाहा नमो भगवते पंचवदनाय पश्चिममुखाय गरुडा